अनंत चक्रपरमदनाय, अनंत दर्शनाय, अनंत ज्ञानाय, अनंत वीर्याय, अनंत सुखाय, सिद्धाय बुद्धाय, दिलोपसंकराय, सत्य ज्ञानाय, सत्य ब्रह्मणे, धरणा भंड मंडिताय, ऋषियारिका, श्रावक श्राविका, प्रमो चतुर्विनाशनाय, भांति विनाशनाय, अभांति विनाशनाय, अपवादमस्माकं मृत्युं अतिकामं रतिकामं क्रोधं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराजभयं सर्वचोरभयं सर्वशत्रुभयं सर्वोपसर्गं सर्वसिंहभयं सर्वव्याधिभयं सर्वपरिघातं सर्वशूलरोगं सर्वगुच्छरोगं सर्वक्षरोगं सर्वश्रीरोगं सर्वजयरोगं सर्वक्षयरोगं सर्वकुरोगं सर्वधर्मारे सर्वगजमारे सर्वाश्वमारे सर्वगोमारे सर्वमहिषमारे सर्वजमारे सर्वधान्यमारे सर्ववृक्षमारे सर्वगुलमारे सर्वपत्रमारे सर्वपुष्पमारे सर्वफलमारे सर्वराष्ट्रमारे सर्वदेशमारे सर्वेशमारे सर्वेतर सापीडाग्निभयां सर्वेदनीयां सर्वमोहनीयां सर्वकर्माष्टकां। ओम सुदर्शन मानसमयम श्रीमान मुकेश चंद जैन, मनोज जैन, नमन जैन, अभिषेक जैन, अमन जैन, रीना रजनी जैन, जैननगर खेड़ा फौजाबाद सह परिवार सकल दिगंबर जैन समाज देवनगर फौजाबाद चक्रविक्रम तेजोबल शौर्यवीर शांति सर्वजनानंदना सर्वभव्यानंदना सर्वगोकुलानंदना सर्वराजानंदना सर्वयजमानंदना सर्वलोकानंदना सर्वदेशानंदना सर्वनंदना सर्वदुःखं हनि हनि दय दय पच पच गुट गुट शीघ्रं शीघ्रं यस्तं सुलोकेषु व्याधिवर्षवर्जितम् अभ्यं क्षेमारोग्यं स्वस्तिरस्तु विधीयते। श्री शांतिरस्तु, शिवमस्तु, जयस्तु, हितमार्गमस्तु, पुष्टिरस्तु, तुष्टिरस्तु, समृद्धिरस्तु, कांतिरस्तु, कल्याणमस्तु, सुखमस्तु, अभिवृद्धिरस्तु, दीर्घायुरस्तु। कुलगोदन्तान्यां श्री चंद्रप्रभा वासुपूज मल्ली वर्धमान पुष्पदा शीतल मणिशुभ्रत नेमिनाथ पार्श्वनाथ इत्येभ्यो नमः। ओम नमो भगवते श्रीमते दक्षिणदोषकमिशाय दिव्यतेजमूर्ति नमः। श्री शांतिनाथाय शांतिकराय सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रूपा मृत्यु विनाशनाय सर्व पर क्षुद्र विनाशनाय सर्व क्षाम डामर विनाशनाय ओम ह्रां ह्रीं रौरः अस्या उषा अरं नमः। सर्व शांतिं कुरु कुरु वसत् स्वाहा। सम्पूजिकानां प्रतिपालिकानां यतीन्द्रशामा तपोदिनानां देशस्य राष्ट्रस्य पुरस्य राज्ञः करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः करोतु शान्तिं भगवान् जिनेन्द्रः। श्री शांतिनाथ भगवान की जय।